भ्यां नवयौवनाभ्याम् परस्पराश्लिष्टवपुद्धराभ्याम् नगेन्द्रकन्या वृषकेतनाभ्याम् नमो नमः शङ्कर नमः नमसिवाभ्याम् सरसोत्सवाभ्यां नमस्कृताभीष्ट परप्रदाभ्याम् नारायणेनाचित पादुकाभ्यां नमो नमः नमःकर पार्वतीभ्या नमः वाभ्याम् उषवाहनाभ्याम् विरिञ्चिविश्विन्द्रसुपूजिताभ्याम् विभूतिपाटीरविलेपनाभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्याम् जयविग्रहाभ्याम् जम्भामुख्यैरभिवन्दिता नमो नमः नमशिवाभ्यां परमौषधाभ्याम् पञ्चाक्षरी पञ्जररञ्जिताभ्याम् प्रपञ्चसृष्टिस्थितिसम्भृताभ्या नमो नमः शङ्कर पार्वतीभ्याम् नमशिवाभ्यामतिसुन्दराभ्याम् अत्यन्तमासक्तहृदम्बुजाभ्याम् शेषलोकैकहितंकरा नमो नमः शङ्कर पार्वतीभ्या नमसि वाख्यां कलिनाशनाभ्याम् कङ्कालकल्याण वपुधराभ्याम् कैलाससे नमो नमशङ्करपार्वतीभ्या नमसिवाभ्याम् असुभापहाभ्याम् अशेषलोकैकविशेषिताभ्याम् अकुण्ठिताभ्याम् स्मृतिसंवृता नमो नमशङ्कर पार्वतीभ्यामस्ति वाभ्यां रथवाहनाभ्यां रवीन्दुवैश्वानरलोचनाभ्याम् प्राकाशङ्काभमुखाम्बुजा नमो नमः शङ्कर पार्वतीभ्याम शिवाभ्यां जटिलन्धराभ्यां जरामृतिभ्यां च विवर्जिताभ्याम् जनार्दनाब्जोद्भवपूजिता नमो नमः शङ्कर पार्वती नमसिवाभ्यां विषमेक्षणाभ्यां विर्वच्चदा मल्लिकदामभृक्ष्या सोभवती शान्तवतीश्वरा नमो नमः शङ्कर पार्वती पशुपालकाभ्याम् जगत्रयी रक्षणबद्धहृत्या समस्तदेवासुरपूजिताभ्याम् नमो नमः शङ्कर पार्वतीभ्या स्तोत्रम् त्रिसञ्जम् शिवपार्वतीभ्यां भक्त्या पठन् द्वादशकं नरोयुः स सर्वसौभाग्यफलानि शतायुरन्ते शिवलोकमेति इति श्रीमत्शङ्कराचार्यविरचितम् उमा महेश्वरस्तोत्रम् सम्पू